नमो नमः। मम नाम सुकान्तप्रामाणिकः। अहं बङ्गप्रदेशस्य मुर्शिदाबादजनपदस्य वास्तव्यः। अहं सम्प्रति केन्द्रीयसंस्कृतविश्वविद्यालयस्य एकलव्यपरिसरे व्याकरणविभागे अतिथि अध्यापकत्वेन कार्यरतोऽस्मि। अहम् अद्य पृथिव्यादीनाम् अभिकर्षणबलम् इति विषयम् आश्रित्य यथामति किञ्चित् वक्तुम् इच्छामि। विशिष्टं ज्ञानं विज्ञानम् इत्युच्यते। वि इत्युपसर्गपूर्वकात् ज्ञ अवबोधने इत्यस्मात् धातोः करणे अर्थे करणाधिकरणयोश्च इति सूत्रेण ल्युटि प्रत्यये विज्ञानमिति शब्दो निष्पद्यते। अमरकोशकृत् कथयति शिल्पादिविषयकबुद्धिः विज्ञानमिति। तद्यथा मोक्षेतिर्ज्ञानम् अन्यत्र विज्ञानं शिल्पशास्त्रयोः इति। सर्वविधविज्ञानस्य आकरो वर्तते वेदः। उक्तञ्च वेदात् सर्वं प्रसिद्ध्यति। वेदेषु प्रतिपादिताः विषयाः एव कालान्तरे अर्वाचीनसंस्कृतवाङ्मये आलोचिताः सन्ति। तत्र सृष्टिविज्ञानं, भूविज्ञानं, जलविज्ञानं, व्योमविज्ञानं, कृषिविज्ञानं, वृक्षविज्ञानं, पदार्थविज्ञानं, वास्तुविज्ञानं, खगोलविज्ञानम् इत्यादयो बहवो विषयाः शास्त्रेषु आलोचिताः। तत्र ब्रह्माण्डस्य सृष्टिर्विषये नासदीयसूक्ते, हिरण्यगर्भसूक्ते, दर्शनेषु च बहूनि तत्त्वानि निरूपितानि सन्ति। तथैव पाराशरशास्त्रे पृथिवीसूक्ते च कृषिविज्ञानं, महाभारते वेदेषु च वृक्षविज्ञानं, ऋषेः कणादस्य वैशेषिकदर्शने पदार्थविज्ञानं तथा ज्योतिषशास्त्रे खगोलविज्ञानं निरूपितम् अस्ति। अत्र भगवता पतञ्जलिना स्वरचिते महाभाष्ये स्थाने अन्तरतमः इति सूत्रस्य प्रत्याख्यानवेलायां निरूपितायाः पृथिव्यादीनाम् अभिकर्षणशक्तेः विषये अहं यथामति किञ्चित् विवक्ष्यामि। अभिकर्षणम् इत्युक्तौ आकर्षणम् इत्यर्थः। प्रपञ्चे विद्यमानस्य प्रत्येकं वस्तुनः एकं स्वाकर्षणबलं विद्यते एव। यः पदार्थः यस्य विकारः स विकारी तं पदार्थम् आकर्षति। यथा कथञ्चिदपि विकारः विकारिणं प्राप्नोति एव। तथैव पृथिव्याः अपि एकम् अभिकर्षणबलं विद्यते। तेन अभिकर्षणबलेन स्वविकारान् सर्वान् अपि पदार्थान् आत्मानं प्रति आकर्षति। प्रायशः 2500 वर्षेभ्यः प्राक् पदार्थविज्ञानस्य जनकः महर्षिः कणादः पृथिव्यादीनाम् अभिकर्षणशक्तिर्विषये वैशेषिकसूत्रैः स्वविचारान् प्रकटयामास। तान् एव काणादान् विषयान् भगवान् पतञ्जलिः महाभाष्ये स्थाने अन्तरतमः इति सूत्रं निराकुर्वाणः प्रतिपादयन् बभूव। अष्टाध्याय्याः प्रथमाध्यायस्य प्रथमे पादे 50तमम् इदं सूत्रं पठितं स्थाने अन्तरतमः इति। स्थाने अन्तरतमः इति पदच्छेदः। द्विपदात्मकं सूत्रम् इदं। स्थाने इति सप्तमी एकवचनम्, अन्तरतमः इति प्रथमा एकवचनम्। अन्तरतमशब्दः सदृशपरः, अतिशयेन अन्तरः इत्यर्थः। स्थानशब्दः प्रसङ्गवाचकः। यथा
दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्युक्ते दर्भाणां प्रसङ्गे इत्यर्थः। षष्ठीस्थानयोगः इत्यतः स्थाने इत्यस्य अनुवर्तमाने अपि पुनः स्थानशब्दग्रहणात् अन्योऽपि वाक्यार्थः सम्पद्यते। ताल्वादिरूपे स्थाने यो अन्तरतमः तत्प्रयुक्तान्तर्यवान् इत्यर्थः। प्रसङ्गे सति सदृशतम आदेशः स्यात् इति सूत्रार्थः। सादृश्यञ्च चतुर्विधं स्थानकृतम् अर्थकृतं गुणकृतं प्रमाणकृतं चेति। तत्र स्थानकृतान्तर्यस्य उदाहरणं भवति शुद्ध्योपास्यः इति। इको एणचि इति सूत्रेण तालुस्थानस्य इकारस्य स्थाने तालुस्थानः यकारः एव आदेशो भवति, न तु वकारादिः। अर्थकृत आन्तर्यस्य उदाहरणम् अस्ति क्रोष्टा इति। त्रिज्वत् क्रोष्टुः इति अर्थतः साम्यम् आश्रित्य क्रोष्टुशब्दस्य स्थाने क्रोष्ट्रि इत्येव आदेशः, न तु धात्रादिः। गुणकृत आन्तर्यस्य उदाहरणं भवति वाग्घरिः इति। झयोः अन्यतरस्याम् इति विधीयमानः पूर्वसवर्णः हकारस्य खकारादेशः। प्रमाणकृतान्तर्यस्य उदाहरणं भवति अमोम् अमू इति। अदसो सेर्धातु दोमः इत्यनेन विधीयमानः उकारादेशः ह्रस्वस्य ह्रस्वः दीर्घस्य दीर्घः। तत्र हि भाष्ये स्थाने अन्तरतमः इति सूत्रम् अनावश्यकम् इत्युक्तम्। किमर्थम् इति चेत् स्वतः एव अन्तरतमा आदेशाः सेत्स्यन्ति। कथमित्युक्तौ समाजेषु समासेषु समवायेषु चास्यतां भागो गृह्यताम् इति कथिते सति न कृशाः कृशैः सह आसते, न गौराः गौरैः सह, अपि तु येषां विद्याजाति धनव्यवहारकृतम् आन्तर्यं भवति तैरेव सह आसते व्यवहरन्ति इत्यर्थः। तथा गावो दिवसं चरितवत्यः गोष्ठं प्राप्य स्ववत्सैः सह एव स्वपन्ति नान्यैः इत्थं तावत् चेतनवत्सु आन्तर्यं स्वतः एव सिद्ध्यति। अचेतनेष्वपि तद्यथा आकाशे क्षिप्तो लोष्टो बहुवेगं गत्वा नोर्ध्वम् आरोहति, न च तिर्यक् गच्छति, अपि तु अधः एव पतति। पृथिवीविकारत्वात् पृथिवीम् एव आप्नोति आन्तर्यतः। तथा अन्तरिक्षस्य सूक्ष्मानां जलानां विकारो भवति धूमः। सः धूमः आकाशे न च तिर्यक् गच्छति नार्वाग् अवरोहति, अपि तु ऊर्ध्वम् एव आरोहति अन्तरिक्षजलस्य विकारत्वात्। अन्तरिक्षजलम् एव प्राप्नोति आन्तर्यतः। तथा सूर्यस्य विकारः अग्निः। अतः अग्निरपि प्रज्वलितः नार्वागवरोहति न च तिर्यक् गच्छति, अपि तु आदित्यविकारत्वात् आदित्यमेव प्राप्नोति आन्तर्यतः। इत्थं भगवान् पतञ्जलिः पृथिव्याः अभिकर्षणशक्तिं ग्रेविटी ऑफ द अर्थ, अंतरिक्ष जलानाम् अभिकर्षणशक्तिं ग्रेविटी ऑफ द इंटरस्टेलर वाटर तथा सूर्यस्य अभिकर्षणशक्तिं ग्रेविटी ऑफ द सन निरूपयामास। उक्तञ्च भाष्ये अन्तरतमवचनं चाशिष्यं योगश्चाप्ययम् अशिष्यः कुतः स्वभावसिद्धत्वादेव। तद्यथा समाजेषु समासेषु
समवायुषु चास्यताम् इत्युक्ते नैव कृशाः कृशैः सह आसते न पाण्डवः पाण्डुभिः अपि तु येषां किञ्चित् अर्थकृतम् आन्तर्यं तैरव सह आसते। तथा गावो दिवसं चरितवत्यो यो यस्याः प्रसवो भवति तेन सह शेरते। तथा यानि एतानि गोयुक्तकानि सङ्गुष्टकानि भवन्ति तानि अन्योन्यम् अपश्यन्ति शब्दं कुर्वन्ति। अचेतनेष्वपि तद्यथा क्षिप्तः लोष्टः बहुवेगं गत्वा न च तिर्यक् गच्छति नोर्ध्वम् आरोहति अपि तु पृथिवीविकारः पृथिवीम् एव गच्छत्यान्तर्यतः। तथा या एता आन्तरिक्ष्याः सूक्ष्मा आपः तासां विकारो धूमः। स धूमः आकाशे निवाते न च तिर्यक् गच्छति नार्वाग् अवरोहति अपि तु अविकारः अपः एव प्राप्नोति आन्तर्यतः। एवं ज्योतिषो विकारो अर्चिराकाशदेशे निवाते सुप्रज्वलितं नैव तिर्यक् गच्छति न च अर्वाग् अवरोहति अपि तु ज्योतिषो विकारो ज्योतिरेव प्राप्नोति आन्तर्यतः। इत्थं भगवान् पतञ्जलिः स्थाने अन्तरतमः इति सूत्रं प्रत्यचक्षाणः पृथिव्यादीनाम् अभिकर्षणशक्तिं प्रत्यपीपदत्। इत्थं स्थाने अन्तरतमः इति सूत्रे वर्णिताम् अभिकर्षणशक्तिं किञ्चित् उक्त्वा विरमामि विस्तरात्। नमो नमः। धन्यवादः।